ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರನ್ನು ಮಂಗಳವಾರದ ದಿನ ಆರಾಧಿಸಿದರೆ ಅತ್ಯಂತ ಶುಭ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ ಅನ್ನುವುದು ನಂಬಿಕೆ ಹಾಗಾಗಿ ಇಂದು ನಾವು ಈಶಪುತ್ರ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ದುರ್ಲಭ ಹಾಗೂ ಪ್ರಭಾವಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವು ದುರದೃಷ್ಟವನ್ನು ನಾಶ ಮಾಡುತ್ತದೆ ಸಂಪತ್ತನ್ನು ಕೊಡುತ್ತದೆ ಮತ್ತು ಶತ್ರು ಬಾಧೆಗೆ ಅಂಕುಶವನ್ನು ಹಾಕುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಮಾಡಿ ಕಾರಣಾಂತರಗಳಿಂದ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ದೇವರ ಧ್ಯಾನ ಮಾಡುತ್ತಾ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ರಕ್ತ ಶುದ್ಧಿಗೆ ಸಂಬಂಧಿಸಿದೆ ರಕ್ತದ ಅಶುದ್ಧಿ ಹಲವಾರು ಚರ್ಮ ರೋಗಗಳಿಗೆ ಜನ್ಮ ಕೊಡುತ್ತದೆ ಹಾಗಾಗಿ ರಕ್ತದ ಶುದ್ಧಿಗಾಗಿ ಇದೊಂದು ಸರಳ ಮನೆ ಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಇಪ್ಪತ್ತ ಒಂದು ಗರಿಕೆ ಹುಲ್ಲುಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಅವುಗಳ ಬೇರುಗಳನ್ನು ಬೇರ್ಪಡಿಸಿ ನಂತರ ಅವುಗಳನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದುಕೊಳ್ಳಿ ತೊಳೆದುಕೊಂಡ ನಂತರ ಆ ಹುಲ್ಲುಗಳನ್ನು ಜಜ್ಜಿಕೊಳ್ಳಿ ಈ ಜಜ್ಜಿದ ಗರಿಕೆ ಹುಲ್ಲನ್ನು ಒಂದು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ನೀರು ಅರ್ಧ ಲೋಟಕ್ಕೆ ಇಳಿಯುವವರೆಗೂ ಬಿಸಿ ಮಾಡಿ ನಂತರ ಈ ಕಷಾಯವನ್ನು ಅಂದರೆ ಅರ್ಧ ಲೋಟ ಕಷಾಯವನ್ನು ಬೆಳಿಗ್ಗೆ ಖಾಲಿ ಹೊಟ್ಟೆಯಲ್ಲಿ ಸೇವಿಸಿ ಹೀಗೆ ಪ್ರತಿದಿನ ಮಾಡಿದರೆ ರಕ್ತ ಶುದ್ಧಿಯಾಗುತ್ತದೆ ನಿನ್ನೆಯ ವಿಡಿಯೋಗೆ ಹೆಚ್ಚು ಬಾರಿ ಕಮೆಂಟ್ ಮಾಡಿದವರ ಪೈಕಿ ಇಬ್ಬರ ಹೆಸರು ಹೀಗಿದೆ ಇಂದಿನ ವಿಡಿಯೋಗೆ ಹೆಚ್ಚು ಬಾರಿ ಕಮೆಂಟ್ ಮಾಡಿದವರ ಪೈಕಿ ಇಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಬುತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಈಶಪುತ್ರ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮಂತ್ರ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् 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 सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रम् च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रम् च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रम् च सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोणगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष च सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रम् च सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोणगात्रम् सुरारातिशत्रुं॑ रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् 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 नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् च सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् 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 नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रं नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्दग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामीषपुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं जपाशोऽ गात्रम् सुरारातिशत्रुं रवीन्द्व॒ग्निनेत्रम् नमामिष पुत्रं जपाशोऽगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम् नमामिष पुत्रं च पाशोऽणगात्रम् सुरारातिशत्रुं रवीन्द्वग्निनेत्रम्